सौन्दर्यलहरी। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतः पुण्यप्रभवति। तनीयां साम्पांसं तव चरणपङ्केरुहभवं विरिञ्चिं सञ्चिन्वन् विरचयति लोकानविकलं। वहत्येनं शौरि कथमपि सहस्रेण शिरसा हरस्वंशुज्जैन्यं भजति भसितो धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरि जडानां चैतन्यस्तवकमकरन्दस्रुतिझरि। दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां द्रंष्टा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीच्य विनय। भयत्रातुं धातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणम्। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमभिक्षोभमनयत्। स्मरोऽपि त्वा नत्वा रतिनयनलेह्येन वपुषा मुनीनामभ्यन्त प्रभवति हि मोहाय महताम्।